आज्ञायाः पालने नित्यं सोत्साहं तत्परो दृढः निर्मानः सरलो यश्च कुर्यात् तत्संगमादरात् हरिर्गुरुश्चरित्रेषु दिव्येषु मानुषेषु यः सस्नेहं दिव्यतादर्शी कुर्यात् तत्संगमादरात् तत्परोऽन्यगुणग्राहे विमुखो दुर्गुणोक्तितः सुहृद्भावी च सत्संगे कुर्यात् तत्संगमादरात् लक्ष्यं यस्यैकमात्रं स्याद् गुरुहरिप्रसन्नता आचारेऽपि विचारेऽपि कुर्यात् तत्संगमादरात् स्वसंप्रदाय ग्रन्थानां यथाशक्ति यथा रुचि संस्कृते प्राकृते वापि कुर्यात् पठन पाठने स्वामी वार्ताः पठे नित्यं तथैव वचनामृतं गुणातीत गुरूणां च चरितं भावतः पठेत् उपदेशाश्चरित्राणि स्वामी नारायण प्रभोः गुणातीत गुरूणां च सत्संगिनां हि जीवनम् अतस्तच्छ्रवणं कुर्याद् मननं निदिध्यासनं महिम्ना श्रद्धया भक्त्या प्रत्यहं शान्तचेतसा सांप्रदायिक सिद्धांत बाधकरं हि यद्वचः पठ्यं श्रव्यं न मन्तव्यं संशयोत्पादकं च यत् स्वामिनारायणे भक्तिं परां दृढयितुं हृदि गुरुहरेः समादेशात् चातुर्मास्ये व्रतं चरेत् चान्द्रायणोपवासादिर्मन्त्रजपः प्रदक्षिणाः कथा श्रुतिर्दण्डवच्च प्रणामा अधिकास्तदा इत्येवमादिरूपेण श्रद्धया प्रीतिपूर्वकं हरिप्रसन्नतां प्राप्तुं विशेषां भक्तिमाचरेत् संप्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्याद् नियमपूर्वकं सर्वै सत्संगिभिः कार्यः प्रीतिं वर्धयितुं हरौ उत्सवा भक्तिभावेन हर्षेणोल्लासतस्तथा जन्ममहोत्सवा नित्यं स्वामिनारायणप्रभोः ब्रह्माक्षरगुरूणां च कर्तव्या भक्तिभावतः हरेर्गुरोर्विशिष्टानां प्रसंगानां दिनेषु च सत्संगिभिर्यथाशक्ति कार्यः पर्वोत्सवा जनैः सवाद्यं कीर्तनं कार्यं पर्वोत्सवेषु भक्तितः महिम्नश्च कथा वार्ता करणीया विशेषतः चैत्रशुक्लनवम्यां हि कार्यं श्रीरामपूजनं कृष्णाष्टम्यां तु कर्तव्यं श्रावणे कृष्णपूजनं शिवरात्रौ हि कर्तव्यं पूजनं शंकरस्य च गणेशं भाद्रशुक्लायां चतुर्थ्यां पूजयेत् तथा मारुतिं आश्विने कृष्ण चतुर्दश्यां हि पूजयेत् मार्गे मन्दिरसंप्राप्तौ तद्देवं प्रणमेद् हृदा।